शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ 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 शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः।
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः।
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः।
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः।
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः। ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः।
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः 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 ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः
ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः ॐ शिवः पातु मां नित्यं शिवः शत्रुविनाशिनः